श्री गणेशाय नमः। अथ गणपति अथर्वशीर्षम्। ओम नमस्ते गणपते तमेव प्रत्यक्षं दत्तमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं उत्तम वच्मि सत्यं वच्मि अवत्वमं वक्तारमो श्रोतारमो दातारमो धातारमो वानुचानमेव शिशः पश्चातात् पुरस्तात् उत्तरात् सर्वतो मां पाहि पाहि समन्तात् तं वायुमयस्तं चिन्मयतं ब्रह्ममयतं सच्चिदानन्दिति तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोसि सर्वजगदं तत्तो जायते सर्वजगदं सर्वजगदं त्वयि लयमेष्यति सर्वजगदं त्वयि प्रत्यति त्वं भूमिरापो अनिलो नमः त्वं चत्वारि वाक्पदानि तं गुणात्रयातीतं तम् अवस्थात्रयातीतं तं देहत्रयातीतं तं कालत्रयातीतं तं मूलाधारसितोऽसि नित्यं तं शक्तित्रयात्मकं तं योगिनो ध्यायन्ते नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं ब्रह्म भूर्भुवस्वरं गणादिपूर्वमुच्चार वर्णादि तदनन्तरम् अनुस्वार पर्वतारर्धेन्दुलसितं तारेन्दुद्धमेतत्त्वम् अनुस्वरूपं गकारोपूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारस्य अन्तरूपं बिन्दुत्तरूपं नादसन्धानं संहिता संधि सैसा गणेश विद्या गणकृषि निच्छन्द गायत्री छंद गणपति देवता ओम गंग गणपति नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तीं प्रचोदयात् एकदन्तं चतुर्हस्तं पासं कुंसधारिणं रदं च वरदं हस्तबिभ्राणं मुसगजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्तांग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात् परमेवं ध्यायति यो नित्यं स योगी योगीनां वरं नमो रथपते नमो गणपते नमो प्रथमपते नमस्ते तु लम्बोदराय दन्ताय विघ्नाशिने शिवसुता श्रीवरदमूर्ते नमो एतदथर्वशीर्षयोजिते स ब्रह्मभयाय कल्पते स सर्वतः सुखमेद्यते स सर्वविघ्नेन बाध्यते स सर्वसुखमेद्यते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाशयति रात्रर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुजानो अपापो भवति सर्वत्र धियानोपविघ्नो भवति धर्मार्थकामो मोक्षं च विदति इदम् अथर्वशीर्षमशिष्येन देयं योधि मोहाद्दास्यति स पाप्यान् भवति सहस्रवर्णात् यं यं कायमते कामं तं तं अनेन साधयेत् अनेन गणपतिम् अभिषति स वाग्मी भवति चतुर्था मनसं जपति स विद्यावान् भवति इति अथर्ववाक्यं ब्रह्माद्या वर्णाद् विद्यात्मि विभेति कदाज्ञोति यो दुर्वाङ्कुर्यति स वैश्रवणोपमो भवति यो लाजति स यशोवान् भवति स मेघावान् भवति यो मोदक सहस्रे नजसि स वाञ्छित फलवाप्नोति यस्याज्य समिद्भवति स सर्वलभते ओम नमः इति वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। जय गणपति दादा जय गणेश। ओम भद्रं कर्णेभिः शून्यं देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रियैरङ्गैस्तुष्टुवासस्तनूभिर्व्यसेम देवहितं यदाय ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न स्वारक्ष अरिष्टनेमिः स्वस्ति नो बृहस्पतिः दधातु। ओम श्री गणेशाय